सर्वेभ्यः अष्टाध्यायीकक्षार्थं स्वागतम्। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नौ व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। Now we'll first chant, practice the first adhyaya. Those who have memorized the first adhyaya, kindly raise your hand. The first adhyaya completely, not just the first pada. All the four padas. Those who have memorized, kindly raise your hand. Arun Kumar Maurya. Ram Mahoday. Ram Maurya. Have you memorized the entire first chapter? All four padas are memorized, Mahoday. Okay. So then I will ask in between. Is it okay? Mahoday. Okay. Start from Vriddhiradi. I will start asking in between. Okay, Mahoday. Vriddhiradaich adeng gunah iko guna vriddhi na dhatu lopa adhadatike niticha didhive vitam halonantara sanyogah mukhanasika vachanonunasikah tulyasa pretnam savarnam na jhalau idude dvivachanam pragrihyam Avyajibhavascha अव्ययी भावश्च सि सर्वनामस्थानं सुरनपुंसकस्य न वेति विभाषा यज्ञन संप्रसारणम् आद्यन्तौ टकितौ वितचोन्त्यात् परः ये च इघ्रश्वादेशे षष्ठी स्थाने योगा येन विधिः येन विधिस्तदन्तस्य वृद्धिर्यस्यामादिस्तद्वृद्धम् वृद्धिर्यस्याचामादिस्तद्वृद्धम् त्यदादीनि च एङ् प्राचान् देशे. Next. Final last sutras. वृद्धिराद्यन्तवदे अव्ययी भाव प्रत्ययस्य लुक् पंचदश. Continue. Second, गाङ्कुटादिभ्यो यिनिङित् विजयित्. While going to the next pada, tell atha dvitiyah padah. अथ द्वितीयः पादः गाङ्कुटादिभ्यो यिनिङित् विजयित् विभाषोर्नोः सार्वधातुकम् अकर्मकाच्च. There are four अकर्मकाच्च. अकर्मकाच्च. Four. Only three, I guess. Three अकर्मकाच्च. प्रकाशनस्थेयकयोश्च उदो नूर्ध्वकर्मणि उपान्मन्त्रकरणे अकर्मकाच्च. Then सम्माननो संजनाचार्यकरण ज्ञानभृति विगणन व्ययेषु नियः स्था कर्तृस्थेचाचर्ये. Next अकर्मकाच्च. Next अकर्मकाच्च is अपन्हवेनः अकर्मकाच्च संप्रतिभ्यामनाध्याने भाषणोपसंभाषा ज्ञान यत्न विमति उपमंत्रणेषु वदः व्यक्तवाचां समुच्चारणे. Next कर्मकाच्च. Next कर्मकाच्च is in I don't know where it starts, Mahoday. The first कर्मकाच्च. You told the second and third. The first कर्मकाच्च. Read down samparibhyascha. Then that is next apannavesneha. That is the second. First one. Upan mantra karane. That's what Upan mantra karane a karma kacha. Udvibhyam tapah. Udvibhyam tapah. Udvibhyam tapah ango yamahanaha samogam ruchi prachi swaratyarthi shruvidibhyah nisamupavibhyokvah samogam ruchi prachi swaratyarthi प्रत्यांभ्याम श्रुवः सदेशितः म्रियते लुङ्लिङ्गोश्च पूर्ववत्सनः आं प्रत्ययवत् क्रियोनुप्रयोगस्य प्रोपाभ्यां युजेर यज्ञपात्रेषु समः क्ष्णुवः. Okay. Another pratyangभ्याम.
this in fourth pada. Pratyangbhyam shubha purvasya karta. Pratyangbhyam purvasya karta. प्रत्यङ्गं शुभः पूर्वस्य प्रत्यांग्भ्यां श्रुवः पूर्वस्य कर्ता प्रत्यानुगृणश्च अभिप्रतिगृणश्च अभिप्रतिगृणश्च साधकतमं करणं दिवः कर्म च परिक्रयणे सम्प्रदानम् अन्यतरस्याम् आधारोऽधिकरणम् आधारो अधिकरणम् अधिशिंस्थासां कर्म अभिनिविशश्च उपान्वध्यां वसः। अस्तु महोदय, अस्तु, धन्यवादः, सम्यक् कण्ठस्थीकृतं। धन्यवादः, धन्यवादाः, वेरि वेल् मेमरैस्ड्। नेक्स्ट् नारायण, नमस्कारः महोदय। नमस्कारः। So both have memorized the first adhyaya, right? आं महोदय। Excellent. Okay. I will ask in between. प्रोपाभ्याम् प्रोपाभ्यां युजैरयज्ञपात्रेषु समः Just a minute. First, only one chant. Who will go first? Narayana or श्रीकृतिः अहं करोमि। श्रीकृतिः? अस्तु, केवलं भवत्येव वदतु। प्रोपाभ्यां युजैरयज्ञपात्रेषु समः क्ष्णुवः भुजो न वने। Okay. Is there any other प्रोपाभ्याम्? प्रोपाभ्यां युजैरयज्ञपात्रेषु तदभूत्। अनन्तरम् अन्यदेकमस्ति वा? प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा अपह्नवेज्ञः अकर्मकाच्च एतत् अकर्मकाच्च सम्प्रतिभ्यामनाध्याने भासनोपसम्भाषाज्ञा भावकर्मणोः कर्तरिकर्मव्यतिहारे न गतिहिंसार्थेभ्यः इतरेतरान्योन्योपपदाच्च निर्विशः परिव्यवेभ्यः कृञः विपराभ्यां जनिकर्तुः प्रकृतिः भुवः प्रभवः कर्मणायमभिप्रैति ससम्प्रदानं तृच्यर्थानां प्रीयमाणः श्लाघन्हुंस्थाशपान्गीप्स्यमानः धारेरुत्तमर्णः स्पृहेरीप्सितः कृधद्रुहेर्ष्यासूयार्थानायं प्रतिकोपः कृधद्रुहोरुपरुधविदमुषज Narayana, don't stop. रुधविद किं रुधविद महोदय? रुधविदमुषग्रहि स्वपि प्रच्छः संश्च निगरणचलनार्थेभ्यः रुधविदमुषग्रहि स्वपि प्रच्छः संश्च रुधविदमुषग्रहि स्वपि प्रच्छः संश्च इको झल् हलन्ताच्च लिंसि चावात्मनेपदेषु निचश्च उच्चैरुदात् निचश्च समुदां तदेव निचश्च पुनः वदतु। इको झल्तः वदतु। इको झल् हलन्ताच्च लिंसि चावात्मनेपदेषु इदानीम् उश्च वा? उश्च वागमः हनस्सि च यमो गन्धने विभाषोपयमने अचश्च उच्चैरुदात्तः सुब्रह्मण्यायां स्वरितस्य तूदात्तः देवब्रह्मणोरनुदात्तः स्वरितात् संहितायामनुदात्तानाम् उदात्तस्वरितपरस्य। श्रीकृतिः, धन्यवादाः। इतोपि किञ्चित् अभ्यासः अपेक्षितः। धन्यवादाः।
नारायणः भवान् वदति वा? अस्तु मोघ अहं पाठयामि हा, अस्तु। न पाठं पाठयामि येन अक्षरसमाम्नायमधिगम्य महेश्वरः अस्ति वक्तुम् अनुवक्तुं कोऽपि अस्ति वा अनुवक्तुं कोऽपि अस्ति वा साई श्रुति राम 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 भवती वदति वा अहं पाठयामि एकनिमिषम् अहं पैनलिस्ट् ऐ विल् कन्वर्ट् यू टु पैनलिस्ट् कैन यू बिकम अ पैनलिस्ट अस्तु तो साई श्रुति सिद्धा अस्ति वा आम् समर्थः पदविधिः समर्थः पदविधिः समर्थः पदविधिः आरम्भे शीर्षकं वदामः अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः समर्थः पदविधिः समर्थः पदविधिः समर्थः पदविधिः स्तुभामन्त्रिते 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 पराङ्गवत्स्वरे प्राङ्गवत्स्वरे प्राङ्गवत्स्वरे पराङ्गवत्स्वरे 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 प्राक्कडारात् प्राकडारात् प्राकडारात् समासः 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 सः सुपा सह सुपा सह सुपा अव्ययीभावः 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 अव्ययं विभक्तिसमीप अव्ययं विभक्तिसमीप अव्ययं विभक्तिसमीप समृद्धि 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 वृद्धि विरुद्धि विरुद्धि अर्थाभाव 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 अत्यया सम्प्रति अत्यया सम्प्रति अत्यया सम्प्रति शब्दप्रादुर्भाव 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 यथानुपूर्व्य पञ्चाद्यात्थानपूर्व्य पञ्च पञ्चाश् पश्चात् पश्चाद्यात्थानुपूर्व्य यौगपद्यसादृश्य व्यौगपद्यसादृश्य सम्पत्तिसाकल्यान्तवचनेषु वचनेषु वचनेषु यथा सादृश्ये यथा सादृश्ये यावदवधारणे यावदवधारणे सुप्रतिनामात्रार्थे सुप्रतिनामात्रार्थे शशलाका अक्षशलाका संख्याः परिणा संख्याः परिणा विभाषा विभाषा अपपरिबहिरञ्चवः अपपरिबहिरञ्चवः पञ्चम्या पञ्चम्या वाङ्मर्यादाभिविध्योः आङ्मर्यादाभिविध्योः
लक्षणेनाभिप्रति आभिमुख्ये लक्षणेनाभिप्रति आभिमुख्ये लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया अनुर्यत्समया यस्य चायामः यस्य चायामः तिष्ठद्गुप्रभृतीनि च तिष्ठद्गुप्रभृतीनि च वारे मध्ये षष्ठ्या वा पारे मध्ये षष्ठ्या वा नदी संख्यावंश्येन संख्यावंश्येन नदीभिश्च नदीभिश्च धन्यवादाः। विहान अस्ति वा? आं सरस्मि अन्यपदार्थे च संज्ञायाम् अन्यपदार्थे च संज्ञायाम् अन्यपदार्थे च संज्ञायाम् तत्पुरुषः तत्पुरुषः गुश्च द्विगुश्च द्वितीयाश्रितातीत द्वितीयाश्रितातीत पतितगतात्यस्त पतितगतात्यस्त प्राप्तापन्नैः प्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे खट्वाक्षेपे सामि कालाः अत्यन्तसंयोगे च अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमानार्थ पूर्वसदृशसमोनार्थ कलह निपुणमिश्रश्लक्ष्णैः कलहनिपुणमिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलम् कर्तृकरणे कृता बहुलम् कृत्यैरधिका अधिकार्थवचने कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनम् अन्नेन व्यञ्जनम् भक्ष्येण मिश्रीकरणम् भक्ष्येण मिश्रीकरणम् चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पञ्चमी भयेन पञ्चमी भयेन अपेता अपेतापोढमुक्त अपेतापोढमुक्त पतितापत्रस्तैरल्पशः पतितापत्रस्तैरल्पशः स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च सिद्धशुष्कपक्वबन्धैश्च ध्वांशेण क्षेपे त्वाङ्क्षेण क्षेपे कृत्यैर्ऋणे कृत्यैर्ऋणे संज्ञायाम्
संज्ञायां तेनाहोरात्रावयवाः तेनाहोरात्रावयवाः तत्र तत्र क्षेपे क्षेपे पात्रे समितादयश्च पात्रे समितादयश्च पूर्वकालैकसर्वजरत् पूर्वकालैकसर्वजरत् पुराणनवकेवलाः पुराणनवकेवलाः समानाधिकरणेन समानाधिकरणेन दिक्सङ्ख्ये संज्ञायाम् दिक्सङ्ख्ये तद्धितार्थोत्तरपदसमाहारे च तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वोद्विगुः संख्यापूर्वोद्विगुः कुत्सितानि कुत्सनैः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः उपमितं सामान् व्याघ्रादिभिः सामान्याप्रयोगे सामान्यप्रयोगे विशेषणं विशेष्येण बहुलम् विशेषणं विशेष्येण बहुलम् पूर्वापरप्रथमचरम पूर्वापरप्रथमचरम जगन्यसमान जघन्यसमान मध्यमध्यमवीराश्च मध्यमध्यमवीराश्च श्रेण्यादयः कृतादिभिः श्रेण्यादयः कृतादिभिः तेन नैविशिष्टेनानै तेन नैविशिष्टेनानै भवता यथा उच्यते तदेव समीचीनं मया यदुच्यते तदसमीचीनं तेन नं विशिष्टेनानै तेन नैविशिष्टेनानै तन्महत् प्रमोत्तमोत्कृष्टाः तन्महत्प्रमोत्तम सन्महत्परमोत्तम उत्कृष्टाः उत्कृष्टाः पूज्यमानैः पूज्यमानैः वृन्दारकनागकुञ्जरैः वृन्दारकनागकुञ्जरैः पूज्यमानम् कतरकतमौ जातिपरिप्रश्ने कतरकतमौ जातिपरिप्रश्ने किं क्षेपे किं क्षेपे कोटायुवतिस्तोक कोटायुवतिस्तोक कतिपयगृष्टिधेनु कतिपयगृष्टिधेनु वशावेहत् बष्कयणी वशावेहद्बष्कयणी प्रवक्तृश्रोत्रिय प्रवक्तृश्रोत्रिय अध्यापकधूर्तैः अध्यापकधूर्तैः जातिः जातिः प्रशंसावचनैश्च
प्रशंसावचनैश्च प्रशंसावचनैश्च युवा खलति पलित युवा खलति पलित वलिनजरतीभिः वलिनजरतीभिः कृत्यतुल्याख्या अजात्या कृत्यतुल्याख्या अजात्या वर्णो वर्णेन वर्णो वर्णेन कुमारश्रमणादिभिः कुमारश्रवणादिभिः चतुष्पादो गर्भिण्या चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च मयूरव्यंसकादयश्च समर्थोऽन्यपदार्थे च सिद्धशुष्क समर्थोऽन्यपदार्थे च सिद्धशुष्क तन्महत् द्वादश सन्महद्द्वादश इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः द्वितीयाध्याये प्रथमः पादः उत्तमं धन्यवादाः अमोघ महोदय अहं अनुवर्तयतु अभ्यासम् अनुवर्तयतु नारायण आं महोदय स्वरादिनिपातमव्ययम् स्वरादिनिपातमव्ययं तद्धितश्चा सर्वविभक्तिः कृन्मेजन्तः क्त्वातोऽसुङ्कसुनः अव्ययीभावश्च सर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इज्ञणः सम्प्रसारणम् आद्यन्तौ टकितौ यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गं सुप्तिगन्तं पदं नः के सिति च स्वादुष्वसर्वनामस्थाने यचिभं तसौमत्वर्थे अयस्मयादीनिच्छन्दसि बहुषु बहुवचनं द्व्येकयोर्द्विवचनैकवचने कारके ध्रुवमपाजेपादानं भीत्रार्थ निर्विशः परिव्यवेभ्यः क्नियः विपराभ्याञ्जेः आङ्गोदो नास्य विहरणे क्रीडोऽनुसम्परिभ्यस्तः क्रीडोऽनुसम्परिभ्यश्च समवप्रविभ्यस्तः प्रकाशनस्थेयाख्ययोश्च उदोऽनूर्ध्वकर्मणि उपान्मन्त्रकरणे अकर्मकाच्च नक्षत्रद्वन्द्वे तिष्ठ पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचन द्विवचन नित्यं पुनः वदतु तिष्य पुनर्वस् तिष्ठ पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम् अनन्तरं चिन्तयतु छन्दसि ततः छन्दसि छन्दसि परेऽपि व्यवहिताश्च वदतु छन्दसि परेऽपि व्यवहिताश्च कर्मप्रवचनीयाः अनुर्लक्षणे तृतीयार्थे अस्तु छन्दसि पुनर्वस्वो अस्मदोद्वयोश्च अस्मदोद्वयोश्च अनन्तरं
फल्गुनी प्रोष्ठपदानां च नक्षत्रे फल्गुनी प्रोष्ठपदानां च नक्षत्रे छन्दसि छन्दसि परेऽपि व्यवहिता छन्दसि पुनर्वस्वरेकवचनम् छन्दसि पुनर्वस्वरेकवचनं व्यवहिताश्च विशाखयोश्च छन्दसि पुनर्वस्वरेकवचनं विशाखयोश्च उदोनु छन्दसि पुनर्वस्वरेकवचनं अस्तु द्वितीयपादः इतोपि सम्यक् अभ्यसनीयः so you need to practice the second pada more okay अस्तु धन्यवादाः सम्यक् उक्तं नेक्स्ट मुक्तलक्ष्मी भगिनी राम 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 उदात्तस्वरित उदातस्वरितपरस्य सन्नः अपृक्तये काल प्रत्ययः तत्पुरुषः समानाधिकरणः कर्मधारयः प्रथमा निर्दिष्टं समास उपसर्जनम् एकविभक्ति च पूर्वनिपाते अर्थवदधातुरप्रत्ययः प्रातिपदिकं कृत्तद्धितसमासाश्च ह्रस्वो नपुंसके प्रातिपदिकस्य गोस्त्रियोरुपसर्जनस्य लुक्तद्धितलुकि इद्गोण्या न विभक्तौ तुस्माः आदिर्निटुडवः शः प्रत्ययस्य चुटु लशक्वतद्धिते तस्य लोपः यथा संख्यमनुदेशः समानां स्वरितेनाधिकारः अनुदातङ्गितात्मने नह्के सुप्तिङन्तं पदं नह्के सिति च स्वादिष्व सर्वनामस्थाने यचिभ्भं तसौ मत्वर्थे अयस्मयादीनि छन्दसि प्रयोजकश्च प्रयोजको सम्पूर्णं सूत्रं प्रयोजको इत्येव वा न सूत्रमध्यभागः मया उक्तः ओ तत्प्रयोजको अस्तु स्वतन्त्रः कर्ता ओ स्वतन्त्रः कर्ता त्वत्प्रयोजको हेतुश्च पुनः वदतु तत् प्रयोजको हेतुश्च प्राग्रीश्वरान्निपाताः चादयो सत्त्वे प्रादयः उपसर्गाक्रियायोगे गतिश्च अधिरीश्वरे विभाषाक्रिये लः परस्मै पदं तङानावात्मने पदं तिङस्त्रीणि त्रीणि विभाषाक्रिये प्रथम विभाषाक्रिये वा प्रथममेव द्वितीयमुक्तं किल तिरोन्तर्धौ विभाषाक्रिये उपाजेन्वाजे साक्षात् प्रभृतीनि च धन्यवादाः सम्यक् उक्तम् इतोपि अभ्यासः करणीयः धन्यवादाः राघवेन्द्र राव महोदय राम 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 महोदय राम राम पूर्णः प्रथमः अध्यायः कण्ठस्थीकृतो वा आं महोदय अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके निति च धीधीवे वीटां हलोनन् प्रथमः दकारः अल्पप्राणः दीधीवे वीटां हलोनन्तरात् संयोगः मुखनासिका वचनोनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् अलोन्त्यस्य निच्च आदेः परस्य अनेकाल्शित् सर्वस्य स्थानि वदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ
न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु द्विर्वचनेचि अदर्शनल्लोपः प्रत्ययस्य लुक्ष्लुलुपः प्रत्ययलोपे प्रत्ययलक्षणं न लुमताङ्गस्य अचोन्त्यादिटि अलोन्त्यात् पूर्व ऊकालो ऊकालोज्झ्रस्वदीर्घप्लुतः अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः तस्यादित उदात्तमर्धरस्वम् एकश्रुतिदूरात् सम्बुद्धौ पुमान् स्त्रिया स्त्रीपुं वच्चा पुमान् स्त्रिया भ्रातृपुत्रौ स्वश्रुदुहितृभ्यां नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्यां पिता मात्रा श्वशुरः श्वश्रुवा त्यदादीनिः सर्वैर्नित्यं ग्राम्यपशुसङ्गेष्वतरुणेषु स्त्री अनन्तरं गाङ्कुटाद्युतुपधात् गाङ्कुटाद्युदुपदात् अपृक्तछन्दसि पुनर्वस्वोस्त्रयोदश इति गाङ्कुटाद्युतुपधादपृक्तश्छन्दसि पुनर्वस्वोस्त्रयोदश गाङ्कुटाद्युदुपदात् अपृक्तछन्दसि अपृक्तश्छन्दस् अपृक्तश्छन्दसि पुनर्वस्वोस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयः पादः अग्रे भूवादयो धातवः उपदेशे जनुनासिक इत् हलन्त्यम् अविभक्तौ तुस्माः आदिर्निटुडवः शः प्रत्ययस्य निपाताः प्राग्रीश्वरान्निपाताः चादयो सत्त्वे प्रादयः उपसर्गक्रियायोगे आख्यातोपयोगे आख्यातोपयोगे जनिकर्तुः प्रकृतिः भुवः दिवः कर्म च दिवः कर्म च परिक्रयणे सम्प्रदानमन्यतरस्याम् आधारोऽधिकरणम् अधिशींस्थासां कर्म अभिनिविशश्च अस्तु धन्यवादाः सम्यक् अभ्यस्तं परम् उच्चारणे किञ्चित् व्यवधानं देयम् just concentrate on subtle aspects like difference between alpa prana mahaprana so that difference is not clearly heard rest all is okay धन्यवादाः सम्यक् उक्तम् so anyone else who have memorized the entire first adhyaya so only 5 people have raised their hands rest no one else has finished the entire first adhyaya okay those who have memorized 3 padas first 3 padas 1 2 3 kindly raise your hand first second and third pada all the 3 if you have memorized kindly raise your hand no one okay those who have memorized only 2 padas first 2 padas kindly raise your hand devamrata pathasarthi Yes, Mahodaya. namaskara how many have you memorized 2, Mahodaya. I'm doing the 3 right now. I didn't have time to do the rest. But I'll do it before Thursday. okay धन्यवादाः you can start Yes, Mahodaya. अथ प्रथमाध्यायः वृद्धिरादैच अदें गुणः एको गुणवृद्धि धातुलोप आर्धधातुके नीति च दीधि वे वेट स्वं रूपं शब्दस्य शब्दसंज्ञा अनुदित्सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य येन विधिस्तदन्तस्य वृद्धिर्यश्चामादिस्तद्वृद्धं यदादीनि च महोदय पुनः वदतु वृद्धिर्यश्चामादिस्तद्वृद्धं वृद्धिर्यस्याचामादिस्तद्वृद्धं वृद्धिर्यश्चामादिस्तद्वृद्धं यस्याचामादि यश्चायामादिस्तद्वृद्धं so you are telling यश्चामादिः
It is not yascha. Yasya chamadihi. Okay, okay, Madhya. Yasya chamadistadvriddham वृद्धिर्यश्च Again, यामादिस्तद्वृद्धं yascha ke. Punah. वृद्धिर्यस्य Yasya chamadistadvruddham. वृद्धिर्यस्यामाया वृद्धिर् Yasya chamadis. यश्चामादिस्तद्वृद्धं Yasya cham. It is not यस्य yaschama. It is yasya chamadi. ओके ओके महोदय यस्य चामादिस्तद्वृद्धं उत्तमं पुनः वदतु वृद्धिर्यस्यामा चामादिस्तद्वृद्धं ओके प्राक्टिस दैट ओके नेक्स्ट ओके महोदय त्यदादीनि च एङ् प्राचान् देशे वृद्धिर् आद्यन्तवद् अव्ययी भावः प्रत्ययस्य लुक् पञ्चदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये प्रथमः पादः कंटिन्यू अस्तु महोदय अथ द्वितीयाध्यायः गाङ्कुटादिभ्योऽन्यनेत् विजयित् विभाषोर्णोः फर्स्ट सूत्र अगेन गाङ्कुटा गाङ्कुटादिभ्योऽन्यनेत् विजयित् इट इज नॉट गिणंगित गिणिन्नंगित ञ्यनन्नित् पुनः गाङ्कुटादिभ्योऽन्यनन्नित् विजयित् विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिट्कित् इन्दि भवति भ्याञ्च मृड मृद दोध कोश क्लेश वस वदह्त्वा रुदविद मोषग्रहि स्वपि रुदविद रुदविद मोषग्रहि स्वपिप्रच्छ संश्च इकोझल् हलन्ताच्च one minute विजयित from there then ओके महोदय विजयित् विभाषोर्णोः सार्वधातुकमपि असंयोगाल्लिखित् इन्दि भवति भ्याञ्च मृड मृद दोध कोश क्लेश वस वदह्त्वा रुदविद मोष मृड मृद गुध कुश क्लेश वदवसक्त्वा ओके महोदय मृड मृद गोध कोश क्लेश वस वदह्त्वा वदवसक्त्वा it is not vasavadahtva you have ओके महोदय interchange the words vadavasak ओके ओके महोदय वदवसह्त्वा मृड मृद दोध कोश क्लेश वदवसह्त्वा रुदविद मोषग्रहि स्वपिप्रच्छ संश्च इकोझल् हलन्ताच्च लिङ्सि च वात्मनेपदेशो लिङ्सि च वात्मनेपदेशो उश्च वागमः हनस्सिच्च यमोगन्धने धन्यवादः भगिनी धन्यवादः सम्यक् उक्तं धन्यवादः but more practice is required अस्तु महोदय अस्तु धन्यवादः okay is there anyone else who has memorized two padas or any two padas first and third second and fourth third and fourth Kirvani I memorized only second pada first pada but I couldn't remember second pada I can okay I will come to you then anyone else who has memorized two padas any two padas no one else is it this is very low number again and again we encourage you to memorize Ashtadhyayi there are a multi-fold benefit of learning Ashtadhyayi or memorizing Ashtadhyayi you will be able to experience that only if you memorize it
again and again, Mahodaya also tells, and I also request everyone to kindly memorize Ashtadhyayi. So daily you need to spend at least 10 to 15 minutes to do the Parayana. If you do Parayanam of Ashtadhyayi every day, automatically it will sit in your mind. Those who would like to do the reading of fourth pada, kindly raise your hand. Girija Krishnamurthy. नमस्कारः Namaskara. आकडारादेका संज्ञा विप्रतिषेधे परं कार्यं यूस्याख्यौ नदी नेङुवङ्स्थानावस्ति स्वामी Again, Bhagini. नेङुवङ्स्थानावस्ति Ne Yangumang. नेयङुवङ् कथं करणीयं Ne Yangumang. नेयङुवङ् समीचीनमस्ति वा समीचीनम्. नेयङुवङ् स्थानावस्त्री स्वामि इति तस्वश्च शेषोऽभ्यसखी पतिस्समास एव स्क्रोल् कर्तुं शक्यते वा किं महोदय न श्रुतं. स्क्रोल् कर्तुं शक्यते वा किं कर्तुं शक्यते? तत् स्क्रोल् दर्शयितुं शक्यते वा स्क्रोल् स्क्रोल् वा क्षम्यताम्. पतिस्समास एव षष्ठीयुक्तच्छन्दसि वा ह्रस्वं लघु संयोगे गुरु दीर्घञ्च यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गं सुप्तिङन्तं पदं नह्ये स्थिति च स्वादिष्व सर्वनामस्थाने यचिभं तथौ मत्वर्थे अयस्मयादीनि छन्दसि बहुषु बहुवचनम्. उत्तमं भगिनि, धन्यवादाः, सम्यक् उक्तं. नेक्स्ट् गीर्वाणी भगिनी, वुड् यु लैक् टु स्टाण्ड्? नमस्कारः. नमस्कारः. कथं पर्यन्तम् 21 आमाम्, 21 वदामि. बहुषु बहुवचनं द्वयेकयोर्द्विवचनैकवचने कारके ध्रुवमपाये पादानं भीत्रार्थानं भयहेतुः पराजेरसोढः वारणार्धानामीप्सितः अन्तर्धौ येनादर्शनमिच्छति आख्यातोपयोगे जनिकर्तुः प्रकृति भुवः प्रभवः कर्मणायमभिप्रेति स सम्प्रदानम् कर्मणायमभिप्रैति स सम्प्रदानम् रुच्यर्थानां प्रीयमाणः श्लाघ्याह्नु. एतद् एकवारं पुनः वदतु महोदय. श्लाघन्हुंस्थाशपां नीप्यमानः. श्लाघ्यह्नु श्लाघंस्थाशपां नीप्स्यमानः धारेरुत्तमर्णः स्पृहेरीप्सितः क्रुधद्रुहेष्ट्यासूयार्धानां यं प्रतिक्रोपः क्रुधद्रुहोरूपसृष्ट्योः कर्म क्रुधद्रोहोरूपसृष्टयोः कर्म राधिक्ष्योर्यस्य विप्रश्नः प्रत्ययाभ्यां श्रुवः पूर्वस्य कर्ता अनुप्रतिगुणश्च. धन्यवाद. नेक्स्ट मेघराज सिंह. नमस्कार. नमस्कारः. अनुप्रतिगृह्णश्च साधकतमं करणं दिवः कर्म च परिक्रयणे सम्प्रदानमन्यतरस्याम् आधारोऽधिकरणम् अधिशिंस्था सांकर्म अभिनिविशश्च
उपान् वध्याङ्वसः. Can you scroll, sir? Little bit. कर्तुरीप्सिततमं कर्म तथा युक्तं चानिप्सितम् अकथितं च गतिबुद्धिप्रत्यवसानार्थशब्दकर्म कर्मकाणामप्मणि कर्तासनौ ऋक्रोन्यतरस्यां ऋक्रोरन्यतरस्याम् it is रन्य ऋक्रोरन्यतरस्यां स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च प्राग्रीश्वरान्निपाताः. स्क्रोल. चादयोः सत्त्वे प्रादयः उपसर्गाः क्रियायोगे गतिश्च. धन्यवादाः भगिनि. धन्यवादः. नेक्स्ट विषादं. राम राम महोदय, प्रयत्नं करोमि. राम ऊर्यादिस्विटा सच्च अनुकरणं च नितिपरम् आदरानादरयोः सतसखी भूषणेलम् अन्तरपरिग्रहे कणे मनसि श्रद्धा प्रतिघाते पुरोव्ययम् अस्तञ्च अच्छगत्यर्थवदेषु अतोनुपदेशे निरोन्दर्थौ विभाषाग्नि उपाजेन्वाजे साक्षात् प्रवृत्तीनि च अनत्यादान उरसि मनसि मध्ये पते निवचने च नित्यं हस्ते पाना उपयमने प्राध्वं बन्धने जीविकोपनिषदावौपम्ये ते प्राग्धातोः छन्दसि परेऽपि व्यवहिताश्च कर्म प्रवचनीयाः अनुर्लक्षणे तृतीयार्थे हीने उपोदिके च अपपरिवर्जने आङ्मर्यादा वचने लक्षणे आलं भगिनि. आलं भगिनि. धन्यवादः. हेमाशंकर. From which number? 91? 90. 90. Oh. लक्षणे तं भूताख्यान भागवीप्सासु प्रतिपर्य नमः अभिरभागे प्रतिनिधि प्रतिदानयोः अधिपरि अनर्थकौ सुपूजायाम् अतिरतिक्रमणे च अपि पदार्थ संभावनान् वसर्ग गर्हासमुच्चयेषु अधिरीश्वरे विभाषागृहे लफ् परस्मैपदम् तगानावात्मने पदम् तिङस्त्रीणि प्रथम मध्यमोत्तमाः तान् एकवचन द्विवचन बहुवचनान् एकशः सुपः विभक्तिश्च युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च अस्मद्युत्तमः शेषे प्रथमः परसत्रिकर्ष संहिता विरामोऽवसानम् आकडारात् बहुषु अनुप्रतिगृण ऊर्यादिच्छन्दसि तिङो दश इति पाणिनीय सूत्रपाठे प्रथमाध्याये चतुर्थः पादः. उत्तमं भगिनि, सम्यक् उक्तं. धन्यवादाः. कंठ I had problem with my throat, sorry. No problem. सम्यक् उक्तं. Well.
So with this we will finish today's class. धन्यवादाः सर्वेपि सम्यक् कण्ठस्थी कृत्वा अग्रिमकक्षायाम् आगच्छन्तु इति प्रार्थ्य विरमामः। Mohoday, ekनिमिषम्. धन्यवादः। वदतु। And any mistakes in my this thing, even I'm having vocal cord problem. So any pronunciation mistakes was there? No. It is okay. That is, you need to practice more. By practice, it will come. That is it. But Mistake no. na. दोषः नाम यत्र यत्र दोषः आसीत् तत्रैव अहम् उक्तवान्। विशिष्य कोऽपि दोषः इति। Okay. धन्यवादः महोदय। धन्यवादाः। सम्यक् धन्यवादाः। सर्वेभ्यः धन्यवादाः। अग्रिमकक्षायां